श्रीकुलवास्तु शांति स्तोत्रम्। कुलदेवतया सार्धं पितृभिः सह संस्थितं वास्तुदोषहरं शान्तिं गृहं मे कुरु शाश्वतां। यत्र दोषा वसन्त्येते दृष्टा अदृष्टहेतवः तत्र शान्तिं प्रयच्छन्तु कुलदेवाः सनातना। भूमिदोषा दिशादोषा गृहदोषाश्च ये स्मृता ते सर्वे नश्यन्तु क्षिप्रं पितृकृपाबलेन वै। यत्र देवाः प्रसन्नाः स्युः तत्र सिद्धिः स्थिरा भवेत्। कुलपितृप्रसादेन वास्तुशुद्धिर्भविष्यति। अग्निवायुसंयुक्तं भूमिमण्डलमाश्रितं दोषः क्लिष्टं गृहं शान्तं कुरुतां पितरः सदा। दृष्टा अदृष्टाश्च ये दोषा वास्तुस्थानसमुद्भवा ते सर्वे लीयतां शीघ्रं कुलशान्त्यनुग्रहात्। गृहस्थस्य सुखं शान्तिं आयुरारोग्यमेव च वर्धयन्तु सदा नित्यं पितरः कुलदेवताः। यत्र वासो मम नित्यं तत्र कल्याणमावहेत्। न नश्येत धर्मवृद्धिश्च वास्तुशुद्ध्या कदाचन। कुलं गृहं च मे नित्यं दोषशून्यं करोतु वै। पितृदेवप्रसादेन शान्तिर्नित्यं प्रवर्तताम्। कुलदेवतया सार्धं पितृभिः सह संस्थितं वास्तुदोषहरं शान्तिं गृहं मे कुरु शाश्वतां। यत्र दोषा वसन्त्येते दृष्टा अदृष्टहेतवः तत्र शान्तिं प्रयच्छन्तु कुलदेवाः सनातना। भूमिदोषा दिशादोषा गृहदोषाश्च ये स्मृता ते सर्वे नश्यन्तु क्षिप्रं पितृकृपाबलेन वै। यत्र देवाः प्रसन्नाः स्युः तत्र सिद्धिः स्थिरा भवेत्। कुलपितृप्रसादेन वास्तुशुद्धिर्भविष्यति। अग्निवायुसंयुक्तं भूमिमण्डलमाश्रितं दोषः क्लिष्टं गृहं शान्तं कुरुतां पितरः सदा। दृष्टा अदृष्टाश्च ये दोषा वास्तुस्थानसमुद्भवा ते सर्वे लीयतां शीघ्रं कुलशान्त्यनुग्रहात्। गृहस्थस्य सुखं शान्तिं आयुरारोग्यमेव च वर्धयन्तु सदा नित्यं पितरः कुलदेवताः। यत्र वासो मम नित्यं तत्र कल्याणमावहेत्। न नश्येत धर्मवृद्धिश्च वास्तुशुद्ध्या कदाचन। कुलं गृहं च मे नित्यं दोषशून्यं करोतु वै। पितृदेवप्रसादेन शान्तिर्नित्यं प्रवर्तताम्। कुलदेवतया सार्धं पितृभिः सह संस्थितं वास्तुदोषहरं शान्तिं गृहं मे कुरु शाश्वतां। यत्र दोषा वसन्त्येते दृष्टा अदृष्टहेतवः तत्र शान्तिं प्रयच्छन्तु कुलदेवाः सनातना। भूमिदोषा दिशादोषा गृहदोषाश्च ये स्मृता ते सर्वे नश्यन्तु क्षिप्रं पितृकृपाबलेन वै। यत्र देवाः प्रसन्नाः स्युः तत्र सिद्धिः स्थिरा भवेत्। कुलपितृप्रसादेन वास्तुशुद्धिर्भविष्यति। अग्निवायुसंयुक्तं भूमिमण्डलमाश्रितं दोषः क्लिष्टं गृहं शान्तं कुरुतां पितरः सदा। दृष्टा अदृष्टाश्च ये दोषा
वास्तुस्थानसमुद्भवा ते सर्वे लीयतां शीघ्रं कुलशान्त्यनुग्रहात् गृहस्थस्य सुखं शान्तिम् आयुरारोग्यमेव च वर्धयन्तु सदा नित्यं पितरः कुलदेवताः यत्र वासो मम नित्यं तत्र कल्याणमावहेत् न नश्येत धर्मवृद्धिश्च वास्तुशुद्ध्या कदाचन कुलं गृहं च मे नित्यं दोषशून्यं करोतु वै पितृदेवप्रसादेन शान्तिर्नित्यं प्रवर्तताम् कुलदेवतया सार्धं पितृभिः सह संस्थितं वास्तुदोषहरं शान्तिं गृहं मे कुरु शाश्वतां यत्र दोषा वसन्त्येते दृष्टा अदृष्टहेतवः तत्र शान्तिं प्रयच्छन्तु कुलदेवाः सनातना भूमिदोषा दिशादोषा गृहदोषाश्च ये स्मृता ते सर्वे नश्यन्तु क्षिप्रं पितृकृपाबलेन वै यत्र देवाः प्रसन्नाः स्युस्तत्र सिद्धिः स्थिरा भवेत् कुलपितृप्रसादेन वास्तुशुद्धिर्भविष्यति अग्निवायुसंयुक्तं भूमिमण्डलमाश्रितं दोषः क्लिष्टं गृहं शान्तं कुरुतां पितरः सदा दृष्टा अदृष्टाश्च ये दोषा वास्तुस्थानसमुद्भवा ते सर्वे लीयतां शीघ्रं कुलशान्त्यनुग्रहात् गृहस्थस्य सुखं शान्तिम् आयुरारोग्यमेव च वर्धयन्तु सदा नित्यं पितरः कुलदेवताः यत्र वासो मम नित्यं तत्र कल्याणमावहेत् न नश्येत धर्मवृद्धिश्च वास्तुशुद्ध्या कदाचन कुलं गृहं च मे नित्यं दोषशून्यं करोतु वै पितृदेवप्रसादेन शान्तिर्नित्यं प्रवर्तताम् कुलदेवतया सार्धं पितृभिः सह संस्थितं वास्तुदोषहरं शान्तिं गृहं मे कुरु शाश्वतां यत्र दोषा वसन्त्येते दृष्टा अदृष्टहेतवः तत्र शान्तिं प्रयच्छन्तु कुलदेवाः सनातना भूमिदोषा दिशादोषा गृहदोषाश्च ये स्मृता ते सर्वे नश्यन्तु क्षिप्रं पितृकृपाबलेन वै यत्र देवाः प्रसन्नाः स्युस्तत्र सिद्धिः स्थिरा भवेत् कुलपितृप्रसादेन वास्तुशुद्धिर्भविष्यति अग्निवायुसंयुक्तं भूमिमण्डलमाश्रितं दोषः क्लिष्टं गृहं शान्तं कुरुतां पितरः सदा दृष्टा अदृष्टाश्च ये दोषा वास्तुस्थानसमुद्भवा ते सर्वे लीयतां शीघ्रं कुलशान्त्यनुग्रहात् गृहस्थस्य सुखं शान्तिम् आयुरारोग्यमेव च वर्धयन्तु सदा नित्यं पितरः कुलदेवताः यत्र वासो मम नित्यं तत्र कल्याणमावहेत् न नश्येत धर्मवृद्धिश्च वास्तुशुद्ध्या कदाचन कुलं गृहं च मे नित्यं दोषशून्यं करोतु वै पितृदेवप्रसादेन शान्तिर्नित्यं प्रवर्तताम् कुलदेवतया सार्धं पितृभिः सह संस्थितं वास्तुदोषहरं शान्तिं गृहं मे कुरु शाश्वतां यत्र दोषा वसन्त्येते दृष्टा अदृष्टहेतवः तत्र शान्तिं प्रयच्छन्तु कुलदेवाः सनातना
भूमिदोषा दिशादोषा गृहदोषाश्च ये स्मृता ते सर्वे नश्यन्तु क्षिप्रं पितृकृपाबलेन वै यत्र देवाः प्रसन्नाः स्युस्तत्र सिद्धिः स्थिरा भवेत् कुलपितृप्रसादेन वास्तुशुद्धिर्भविष्यति अग्निवायुसंयुक्तं भूमिमण्डलमाश्रितं दोषः क्लिष्टं गृहं शान्तं कुरुतां पितरः सदा दृष्टा अदृष्टाश्च ये दोषा वास्तुस्थानसमुद्भवा ते सर्वे लीयतां शीघ्रं कुलशान्त्यनुग्रहात् गृहस्थस्य सुखं शान्तिम् आयुरारोग्यमेव च वर्धयन्तु सदा नित्यं पितरः कुलदेवताः यत्र वासो मम नित्यं तत्र कल्याणमावहेत् न नश्येत धर्मवृद्धिश्च वास्तुशुद्ध्या कदाचन कुलं गृहं च मे नित्यं दोषशून्यं करोतु वै पितृदेवप्रसादेन शान्तिर्नित्यं प्रवर्तताम् कुलदेवतया सार्धं पितृभिः सह संस्थितं वास्तुदोषहरं शान्तिं गृहं मे कुरु शाश्वतां यत्र दोषा वसन्त्येते दृष्टा अदृष्टहेतवः तत्र शान्तिं प्रयच्छन्तु कुलदेवाः सनातना भूमिदोषा दिशादोषा गृहदोषाश्च ये स्मृता ते सर्वे नश्यन्तु क्षिप्रं पितृकृपाबलेन वै यत्र देवाः प्रसन्नाः स्युस्तत्र सिद्धिः स्थिरा भवेत् कुलपितृप्रसादेन वास्तुशुद्धिर्भविष्यति अग्निवायुसंयुक्तं भूमिमण्डलमाश्रितं दोषः क्लिष्टं गृहं शान्तं कुरुतां पितरः सदा दृष्टा अदृष्टाश्च ये दोषा वास्तुस्थानसमुद्भवा ते सर्वे लीयतां शीघ्रं कुलशान्त्यनुग्रहात् गृहस्थस्य सुखं शान्तिम् आयुरारोग्यमेव च वर्धयन्तु सदा नित्यं पितरः कुलदेवताः यत्र वासो मम नित्यं तत्र कल्याणमावहेत् न नश्येत धर्मवृद्धिश्च वास्तुशुद्ध्या कदाचन कुलं गृहं च मे नित्यं दोषशून्यं करोतु वै पितृदेवप्रसादेन शान्तिर्नित्यं प्रवर्तताम् कुलदेवतया सार्धं पितृभिः सह संस्थितं वास्तुदोषहरं शान्तिं गृहं मे कुरु शाश्वतां यत्र दोषा वसन्त्येते दृष्टा अदृष्टहेतवः तत्र शान्तिं प्रयच्छन्तु कुलदेवाः सनातना भूमिदोषा दिशादोषा गृहदोषाश्च ये स्मृता ते सर्वे नश्यन्तु क्षिप्रं पितृकृपाबलेन वै यत्र देवाः प्रसन्नाः स्युस्तत्र सिद्धिः स्थिरा भवेत् कुलपितृप्रसादेन वास्तुशुद्धिर्भविष्यति अग्निवायुसंयुक्तं भूमिमण्डलमाश्रितं दोषः क्लिष्टं गृहं शान्तं कुरुतां पितरः सदा दृष्टा अदृष्टाश्च ये दोषा वास्तुस्थानसमुद्भवा ते सर्वे लीयतां शीघ्रं कुलशान्त्यनुग्रहात् गृहस्थस्य सुखं शान्तिम् आयुरारोग्यमेव च वर्धयन्तु सदा नित्यं पितरः कुलदेवताः यत्र वासो मम नित्यं तत्र कल्याणमावहेत्
न नश्येत धर्मवृद्धिश्च वास्तुशुद्ध्या कदाचन कुलं गृहं च मे नित्यं दोषशून्यं करोतु वै पितृदेवप्रसादेन शान्तिर्नित्यं प्रवर्तताम् कुलदेवतया सार्धं पितृभिः सह संस्थितं वास्तुदोषहरं शान्तिं गृहं मे कुरु शाश्वताम् यत्र दोषा वसन्त्येते दृष्टा अदृष्टहेतवः तत्र शान्तिं प्रयच्छन्तु कुलदेवाः सनातना भूमिदोषा दिशादोषा गृहदोषाश्च ये स्मृता ते सर्वे नश्यन्तु क्षिप्रं पितृकृपाबलेन वै यत्र देवाः प्रसन्नाः स्युस्तत्र सिद्धिः स्थिरा भवेत् कुलपितृप्रसादेन वास्तुशुद्धिर्भविष्यति अग्निवायुसंयुक्तं भूमिमण्डलमाश्रितं दोषः क्लिष्टं गृहं शान्तं कुरुतां पितरः सदा दृष्टा अदृष्टाश्च ये दोषा वास्तुस्थानसमुद्भवा ते सर्वे लीयतां शीघ्रं कुलशान्त्यनुग्रहात् गृहस्थस्य सुखं शान्तिं आयुरारोग्यमेव च वर्धयन्तु सदा नित्यं पितरः कुलदेवताः यत्र वासो मम नित्यं तत्र कल्याणमावहेत् न नश्येत धर्मवृद्धिश्च वास्तुशुद्ध्या कदाचन कुलं गृहं च मे नित्यं दोषशून्यं करोतु वै पितृदेवप्रसादेन शान्तिर्नित्यं प्रवर्तताम् कुलदेवतया सार्धं पितृभिः सह संस्थितं वास्तुदोषहरं शान्तिं गृहं मे कुरु शाश्वताम् यत्र दोषा वसन्त्येते दृष्टा अदृष्टहेतवः तत्र शान्तिं प्रयच्छन्तु कुलदेवाः सनातना भूमिदोषा दिशादोषा गृहदोषाश्च ये स्मृता ते सर्वे नश्यन्तु क्षिप्रं पितृकृपाबलेन वै यत्र देवाः प्रसन्नाः स्युस्तत्र सिद्धिः स्थिरा भवेत् कुलपितृप्रसादेन वास्तुशुद्धिर्भविष्यति अग्निवायुसंयुक्तं भूमिमण्डलमाश्रितं दोषः क्लिष्टं गृहं शान्तं कुरुतां पितरः सदा दृष्टा अदृष्टाश्च ये दोषा वास्तुस्थानसमुद्भवा ते सर्वे लीयतां शीघ्रं कुलशान्त्यनुग्रहात् गृहस्थस्य सुखं शान्तिं आयुरारोग्यमेव च वर्धयन्तु सदा नित्यं पितरः कुलदेवताः यत्र वासो मम नित्यं तत्र कल्याणमावहेत् न नश्येत धर्मवृद्धिश्च वास्तुशुद्ध्या कदाचन कुलं गृहं च मे नित्यं दोषशून्यं करोतु वै पितृदेवप्रसादेन शान्तिर्नित्यं प्रवर्तताम् कुलदेवतया सार्धं पितृभिः सह संस्थितं वास्तुदोषहरं शान्तिं गृहं मे कुरु शाश्वताम् यत्र दोषा वसन्त्येते दृष्टा अदृष्टहेतवः तत्र शान्तिं प्रयच्छन्तु कुलदेवाः सनातना भूमिदोषा दिशादोषा गृहदोषाश्च ये स्मृता ते सर्वे नश्यन्तु क्षिप्रं पितृकृपाबलेन वै यत्र देवाः प्रसन्नाः स्युस्तत्र सिद्धिः स्थिरा भवेत् कुलपितृप्रसादेन वास्तुशुद्धिर्भविष्यति अग्निवायुसंयुक्तं
भूमिमण्डलमाश्रितं दोषः क्लिष्टं गृहं शान्तं कुरुतां पितरः सदा दृष्टा अदृष्टाश्च ये दोषा वास्तुस्थानसमुद्भवा ते सर्वे लीयतां शीघ्रं कुलशान्त्यनुग्रहात् गृहस्थस्य सुखं शान्तिम् आयुरारोग्यमेव च वर्धयन्तु सदा नित्यं पितरः कुलदेवताः यत्र वासो मम नित्यं तत्र कल्याणमावहेत् न नश्येत धर्मवृद्धिश्च वास्तुशुद्ध्या कदाचन कुलं गृहं च मे नित्यं दोषशून्यं करोतु वै पितृदेवप्रसादेन शान्तिर्नित्यं प्रवर्तताम् कुलदेवतया सार्धं पितृभिः सह संस्थितं वास्तुदोषहरं शान्तिं गृहं मे कुरु शाश्वतां यत्र दोषा वसन्त्येते दृष्टा अदृष्टहेतवः तत्र शान्तिं प्रयच्छन्तु कुलदेवाः सनातना भूमिदोषा दिशादोषा गृहदोषाश्च ये स्मृता ते सर्वे नश्यन्तु क्षिप्रं पितृकृपाबलेन वै यत्र देवाः प्रसन्नाः स्युः तत्र सिद्धिः स्थिरा भवेत् कुलपितृप्रसादेन वास्तुशुद्धिर्भविष्यति अग्निवायुसंयुक्तं भूमिमण्डलमाश्रितं दोषः क्लिष्टं गृहं शान्तं कुरुतां पितरः सदा दृष्टा अदृष्टाश्च ये दोषा वास्तुस्थानसमुद्भवा ते सर्वे लीयतां शीघ्रं कुलशान्त्यनुग्रहात् गृहस्थस्य सुखं शान्तिम् आयुरारोग्यमेव च वर्धयन्तु सदा नित्यं पितरः कुलदेवताः यत्र वासो मम नित्यं तत्र कल्याणमावहेत् न नश्येत धर्मवृद्धिश्च वास्तुशुद्ध्या कदाचन कुलं गृहं च मे नित्यं दोषशून्यं करोतु वै पितृदेवप्रसादेन शान्तिर्नित्यं प्रवर्ततां कुलदेवतया सार्धं पितृभिः सह संस्थितं वास्तुदोषहरं शान्तिं गृहं मे कुरु शाश्वतां यत्र दोषा वसन्त्येते दृष्टा अदृष्टहेतवः तत्र शान्तिं प्रयच्छन्तु कुलदेवाः सनातना भूमिदोषा दिशादोषा गृहदोषाश्च ये स्मृता ते सर्वे नश्यन्तु क्षिप्रं पितृकृपाबलेन वै यत्र देवाः प्रसन्नाः स्युः तत्र सिद्धिः स्थिरा भवेत् कुलपितृप्रसादेन वास्तुशुद्धिर्भविष्यति अग्निवायुसंयुक्तं भूमिमण्डलमाश्रितं दोषः क्लिष्टं गृहं शान्तं कुरुतां पितरः सदा दृष्टा अदृष्टाश्च ये दोषा वास्तुस्थानसमुद्भवा ते सर्वे लीयतां शीघ्रं कुलशान्त्यनुग्रहात् गृहस्थस्य सुखं शान्तिम् आयुरारोग्यमेव च वर्धयन्तु सदा नित्यं पितरः कुलदेवताः यत्र वासो मम नित्यं तत्र कल्याणमावहेत् न नश्येत धर्मवृद्धिश्च वास्तुशुद्ध्या कदाचन कुलं गृहं च मे नित्यं दोषशून्यं करोतु वै पितृदेवप्रसादेन शान्तिर्नित्यं प्रवर्ततां कुलदेवतया सार्धं पितृभिः सह संस्थितं वास्तुदोषहरं शान्तिं गृहं मे कुरु शाश्वतां
यत्र दोषा वसन्त्येते दृष्टा अदृष्टहेतवः तत्र शान्तिं प्रयच्छन्तो कुलदेवाः सनातना भूमिदोषा दिशादोषा गृहदोषाश्च ये स्मृता ते सर्वे नश्यन्तु क्षिप्रं पितृकृपाबलेन वै यत्र देवाः प्रसन्नाः स्युस्तत्र सिद्धिः स्थिरा भवेत् कुलपितृप्रसादेन वास्तुशुद्धिर्भविष्यति अग्निवायुसंयुक्तं भूमिमण्डलमाश्रितं दोषः क्लिष्टं गृहं शान्तं कुरुतां पितरः सदा दृष्टा अदृष्टाश्च ये दोषा वास्तुस्थानसमुद्भवा ते सर्वे लीयतां शीघ्रं कुलशान्त्यनुग्रहात् गृहस्थस्य सुखं शान्तिं आयुरारोग्यमेव च वर्धयन्तु सदा नित्यं पितरः कुलदेवताः यत्र वासो मम नित्यं तत्र कल्याणमावहेत् न नश्येत धर्मवृद्धिश्च वास्तुशुद्ध्या कदाचन कुलं गृहं च मे नित्यं दोषशून्यं करोतु वै पितृदेवप्रसादेन शान्तिर्नित्यं प्रवर्ततां कुलदेवतया सार्धं पितृभिः सह संस्थितं वास्तुदोषहरं शान्तिं गृहं मे कुरु शाश्वतां यत्र दोषा वसन्त्येते दृष्टा अदृष्टहेतवः तत्र शान्तिं प्रयच्छन्तो कुलदेवाः सनातना भूमिदोषा दिशादोषा गृहदोषाश्च ये स्मृता ते सर्वे नश्यन्तु क्षिप्रं पितृकृपाबलेन वै यत्र देवाः प्रसन्नाः स्युस्तत्र सिद्धिः स्थिरा भवेत् कुलपितृप्रसादेन वास्तुशुद्धिर्भविष्यति अग्निवायुसंयुक्तं भूमिमण्डलमाश्रितं दोषः क्लिष्टं गृहं शान्तं कुरुतां पितरः सदा दृष्टा अदृष्टाश्च ये दोषा वास्तुस्थानसमुद्भवा ते सर्वे लीयतां शीघ्रं कुलशान्त्यनुग्रहात् गृहस्थस्य सुखं शान्तिं आयुरारोग्यमेव च वर्धयन्तु सदा नित्यं पितरः कुलदेवताः यत्र वासो मम नित्यं तत्र कल्याणमावहेत् न नश्येत धर्मवृद्धिश्च वास्तुशुद्ध्या कदाचन कुलं गृहं च मे नित्यं दोषशून्यं करोतु वै पितृदेवप्रसादेन शान्तिर्नित्यं प्रवर्ततां कुलदेवतया सार्धं पितृभिः सह संस्थितं वास्तुदोषहरं शान्तिं गृहं मे कुरु शाश्वतां यत्र दोषा वसन्त्येते दृष्टा अदृष्टहेतवः तत्र शान्तिं प्रयच्छन्तो कुलदेवाः सनातना भूमिदोषा दिशादोषा गृहदोषाश्च ये स्मृता ते सर्वे नश्यन्तु क्षिप्रं पितृकृपाबलेन वै यत्र देवाः प्रसन्नाः स्युस्तत्र सिद्धिः स्थिरा भवेत् कुलपितृप्रसादेन वास्तुशुद्धिर्भविष्यति अग्निवायुसंयुक्तं भूमिमण्डलमाश्रितं दोषः क्लिष्टं गृहं शान्तं कुरुतां पितरः सदा दृष्टा अदृष्टाश्च ये दोषा वास्तुस्थानसमुद्भवा ते सर्वे लीयतां शीघ्रं कुलशान्त्यनुग्रहात् गृहस्थस्य सुखं शान्तिं आयुरारोग्यमेव च वर्धयन्तु सदा नित्यं
पितरः कुलदेवताः। यत्र वासो मम नित्यं तत्र कल्याणमावहेत्। न नश्येत धर्मवृद्धिश्च वास्तुशुद्ध्या कदाचन। कुलं गृहं च मे नित्यं दोषशून्यं करोतु वै। पितृदेवप्रसादेन शान्तिर्नित्यं प्रवर्तताम्। कुलदेवतया सार्धं पितृभिः सह संस्थितं वास्तुदोषहरं शान्तिं गृहं मे कुरु शाश्वताम्। यत्र दोषा वसन्त्येते दृष्टा अदृष्टहेतवः तत्र शान्तिं प्रयच्छन्तु कुलदेवाः सनातना। भूमिदोषा दिशादोषा गृहदोषाश्च ये स्मृता ते सर्वे नश्यन्तु क्षिप्रं पितृकृपाबलेन वै। यत्र देवाः प्रसन्नाः स्युस्तत्र सिद्धिः स्थिरा भवेत्। कुलपितृप्रसादेन वास्तुशुद्धिर्भविष्यति। अग्निवायुसंयुक्तं भूमिमण्डलमाश्रितं दोषः क्लिष्टं गृहं शान्तं कुरुतां पितरः सदा। दृष्टा अदृष्टाश्च ये दोषा वास्तुस्थानसमुद्भवा ते सर्वे लीयतां शीघ्रं कुलशान्त्यनुग्रहात्। गृहस्थस्य सुखं शान्तिं आयुरारोग्यमेव च वर्धयन्तु सदा नित्यं पितरः कुलदेवताः। यत्र वासो मम नित्यं तत्र कल्याणमावहेत्। न नश्येत धर्मवृद्धिश्च वास्तुशुद्ध्या कदाचन। कुलं गृहं च मे नित्यं दोषशून्यं करोतु वै। पितृदेवप्रसादेन शान्तिर्नित्यं प्रवर्तताम्। कुलदेवतया सार्धं पितृभिः सह संस्थितं वास्तुदोषहरं शान्तिं गृहं मे कुरु शाश्वताम्। यत्र दोषा वसन्त्येते दृष्टा अदृष्टहेतवः तत्र शान्तिं प्रयच्छन्तु कुलदेवाः सनातना। भूमिदोषा दिशादोषा गृहदोषाश्च ये स्मृता ते सर्वे नश्यन्तु क्षिप्रं पितृकृपाबलेन वै। यत्र देवाः प्रसन्नाः स्युस्तत्र सिद्धिः स्थिरा भवेत्। कुलपितृप्रसादेन वास्तुशुद्धिर्भविष्यति। अग्निवायुसंयुक्तं भूमिमण्डलमाश्रितं दोषः क्लिष्टं गृहं शान्तं कुरुतां पितरः सदा। दृष्टा अदृष्टाश्च ये दोषा वास्तुस्थानसमुद्भवा ते सर्वे लीयतां शीघ्रं कुलशान्त्यनुग्रहात्। गृहस्थस्य सुखं शान्तिं आयुरारोग्यमेव च वर्धयन्तु सदा नित्यं पितरः कुलदेवताः। यत्र वासो मम नित्यं तत्र कल्याणमावहेत्। न नश्येत धर्मवृद्धिश्च वास्तुशुद्ध्या कदाचन। कुलं गृहं च मे नित्यं दोषशून्यं करोतु वै। पितृदेवप्रसादेन शान्तिर्नित्यं प्रवर्तताम्। कुलदेवतया सार्धं पितृभिः सह संस्थितं वास्तुदोषहरं शान्तिं गृहं मे कुरु शाश्वताम्। यत्र दोषा वसन्त्येते दृष्टा अदृष्टहेतवः तत्र शान्तिं प्रयच्छन्तु कुलदेवाः सनातना। भूमिदोषा दिशादोषा गृहदोषाश्च ये स्मृता ते सर्वे नश्यन्तु क्षिप्रं पितृकृपाबलेन वै। यत्र देवाः प्रसन्नाः स्युस्तत्र सिद्धिः स्थिरा भवेत्।
कुलपितृप्रसादेन वास्तुशुद्धिर्भविष्यति। अग्निवायुसंयुक्तं भूमिमण्डलमाश्रितं दोषः क्लिष्टं गृहं शान्तं कुरुतां पितरः सदा। दृष्टा अदृष्टाश्च ये दोषा वास्तुस्थानसमुद्भवा ते सर्वे लीयतां शीघ्रं कुलशान्त्यनुग्रहात्। गृहस्थस्य सुखं शान्तिं आयुरारोग्यमेव च वर्धयन्तु सदा नित्यं पितरः कुलदेवताः। यत्र वासो मम नित्यं तत्र कल्याणमावहेत्। न नश्येत धर्मवृद्धिश्च वास्तुशुद्ध्या कदाचन। कुलं गृहं च मे नित्यं दोषशून्यं करोतु वै। पितृदेवप्रसादेन शान्तिर्नित्यं प्रवर्ततां। कुलदेवतया सार्धं पितृभिः सह संस्थितं वास्तुदोषहरं शान्तिं गृहं मे कुरु शाश्वतां। यत्र दोषा वसन्त्येते दृष्टा अदृष्टहेतवः तत्र शान्तिं प्रयच्छन्तु कुलदेवाः सनातना। भूमिदोषा दिशादोषा गृहदोषाश्च ये स्मृता ते सर्वे नश्यन्तु क्षिप्रं पितृकृपाबलेन वै। यत्र देवाः प्रसन्नाः स्युस्तत्र सिद्धिः स्थिरा भवेत्। कुलपितृप्रसादेन वास्तुशुद्धिर्भविष्यति। अग्निवायुसंयुक्तं भूमिमण्डलमाश्रितं दोषः क्लिष्टं गृहं शान्तं कुरुतां पितरः सदा। दृष्टा अदृष्टाश्च ये दोषा वास्तुस्थानसमुद्भवा ते सर्वे लीयतां शीघ्रं कुलशान्त्यनुग्रहात्। गृहस्थस्य सुखं शान्तिं आयुरारोग्यमेव च वर्धयन्तु सदा नित्यं पितरः कुलदेवताः। यत्र वासो मम नित्यं तत्र कल्याणमावहेत्। न नश्येत धर्मवृद्धिश्च वास्तुशुद्ध्या कदाचन। कुलं गृहं च मे नित्यं दोषशून्यं करोतु वै। पितृदेवप्रसादेन शान्तिर्नित्यं प्रवर्ततां। कुलदेवतया सार्धं पितृभिः सह संस्थितं वास्तुदोषहरं शान्तिं गृहं मे कुरु शाश्वतां। यत्र दोषा वसन्त्येते दृष्टा अदृष्टहेतवः तत्र शान्तिं प्रयच्छन्तु कुलदेवाः सनातना। भूमिदोषा दिशादोषा गृहदोषाश्च ये स्मृता ते सर्वे नश्यन्तु क्षिप्रं पितृकृपाबलेन वै। यत्र देवाः प्रसन्नाः स्युस्तत्र सिद्धिः स्थिरा भवेत्। कुलपितृप्रसादेन वास्तुशुद्धिर्भविष्यति। अग्निवायुसंयुक्तं भूमिमण्डलमाश्रितं दोषः क्लिष्टं गृहं शान्तं कुरुतां पितरः सदा। दृष्टा अदृष्टाश्च ये दोषा वास्तुस्थानसमुद्भवा ते सर्वे लीयतां शीघ्रं कुलशान्त्यनुग्रहात्। गृहस्थस्य सुखं शान्तिं आयुरारोग्यमेव च वर्धयन्तु सदा नित्यं पितरः कुलदेवताः। यत्र वासो मम नित्यं तत्र कल्याणमावहेत्। न नश्येत धर्मवृद्धिश्च वास्तुशुद्ध्या कदाचन। कुलं गृहं च मे नित्यं दोषशून्यं करोतु वै। पितृदेवप्रसादेन शान्तिर्नित्यं प्रवर्ततां। श्रीकुलवास्तुशान्तिस्तोत्रम्
श्रीकुलदेवार्पणमस्तु।